After searching the southern direction filled with mountains, the vanaras see a huge and wide open cavity. Its name is Rikshabilaha. The vanaras are all tired, hungry, and thirsty. Then Hanuman, an expert in the woods, says to all the vanaras, "We are all tired after searching the regions of the south, yet we never see Sita. From this cavity, many birds like swans and crouchers with sarasas come out getting drenched. There must be some well or pool. That is why these trees around here are pleasant with leaves and flowers." Hearing the words of Hanuman, they all enter into that hair-stirring cavity. Then they see the lotus pools with pure water, golden lotuses and fish. They also see devadaru substances, sandalwood sticks, tubers and fruits. They see luscious honey, fine clothes, exotic blankets and deerskins. Searching around, the luminous vanaras see a woman at a short distance. She is a woman of austerity. She has controlled her appetite, wears only tree barks and shines. The vanaras are amazed by seeing her. मयः नाम्ना एकः तेजस्वी मायावी च दानवः आसीत् तेन इदं सर्वं काञ्चनं वनं मायया निर्मितं पूर्वं दानवमुख्यानां विश्वकर्मवत् बभूव इदं दिव्यम् उत्तमं भवनं तेन निर्मितम् मयः सहस्राणि वर्षाणि महावने तपः तप्त्वा पितामहात् औशनसं वरं प्राप्तवान् सः वनं निर्माय सुखितः कालम् उवास अपसरसि हेमायां सप्तं पुरन्दरः वज्रं स्वीकृत्य जघान इदं गृहं वनं च हेमायै दीर्घकालाय ब्रह्मणा दत्तम् अहं मेरुसावर्णेः पुत्री अस्मि मम नाम स्वयं प्रभा हेमायाः इदं भवनं रक्षामि मम सखी हेमा नृत्यगीतविशारदा मह्यम् इदम् उत्तमं भवनं रक्षितुं दत्तवती भवन्तः सर्वे कस्य कार्यहेतोः इदं दुर्गं वनं प्राप्तवन्तः इमानि फलानि मूलानि च खादित्वा पीत्वा च सर्वम् आगमनकारणं वदन्तु भो वानराः यदि भवतां दुःखं गतं तर्हि भवन्तः श्राव्यं कथां वदन्तु सर्वस्य लोकस्य राजा इन्द्रोपमः श्रीमान् दाशरथिः राघवः दण्डकावनं प्रविष्टः तस्य भार्यां रावणः बलेन जनस्थानात् अपहृतवान् तस्य मित्रं वीरः सुग्रीवनाम्नः वानरमुख्यानां राजा तेन वयं प्रस्थापिताः घोरैः वानरैः अङ्गदप्रमुखैः दक्षिणां यमरक्षिताम् आगतवन्तः सर्वे गत्वा सीताम् अन्वेषयन्तु अन्वेषयन्तः वयम् इमां तिमिरावृतां गुहां प्रविष्टवन्तः वयं बुभुक्षा पिपासाभिः पीडिताः त्वया अस्माभिः आतिथ्यधर्मेण दत्तानि फलानि मूलानि च अस्माभिः भुक्तानि ब्रूहि प्रत्युपकारार्थं ते वानराः किं कुर्वन्तु एतच्छ्रुत्वा स्वयं प्रभा सर्वान् वानरान् इदम् उवाच सर्वेषां परितुष्टास्मि वानराणां तरस्विनां चरन्त्या मम धर्मेण न कार्यम् इह केनचित् अंदर की सेतु बंधना सॉन्ग पाड़ता
Mama,
पशुपतिरंजन राम
सुन्दरवगना राम राम लक्ष्मण सेवित राम राम लक्ष्मी मनोहरा राम राम सूक्ष्म स्वरूपा राम राम सुन्दरवगना राम राम दशरथ नन्दन राम राम दया सागरा राम राम आत्मा राम आत्मा राम आनंद रमणा अच्युत केशव हरि नारायण आत्मा राम आनंद रमणा अच्युत केशव हरि नारायण भव भय हरण वंदित चरण भव भय हरण वंदित भज रे रे मानस रवि जादिवा
बुध गुरु शुक्र शनि शर राहु केतु ने तारम राजा कुमारम राम पवन जप्त मवनि च मनोहरम राजा कुमारम राम पवन वासुदेवं हरिं भज रे Thank you.
Thank you.